नमः पाणिनये नमो नमः नमः सर्वेभ्यः मित्राणि भवतां सर्वेषां हार्दं स्वागतम्। अधुना वयं वैयाकरणसिद्धान्तकौमुद्याः कारकप्रकरणे तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां पुनः चतुर्थी चाशिष्यायुष्य मद्रभद्रकुशलसुखार्थहितैः इति सूत्रद्वयं पठामः। यदि भवन्तः समीपे सिद्धान्तकौमुदी पुस्तकं वर्तते तर्हि भवन्तः सूत्रद्वयं पश्यन्तु। सवृत्तिकं वयं सूत्रद्वयं पठामः। तर्हि प्रथमं सूत्रमस्ति तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्याम् इति। पश्यतु, तुल्यार्थैः इति एकं पदम्, अतुलोपमाभ्याम् इति द्वितीयं पदम्। तृतीया इति अपरं पदम्। अन्यतरस्याम् इति चतुर्थं पदम्। प्रथमं कार्यम् अस्माकं पदच्छेदः, तदनन्तरं पदार्थक्तिः। किं पदं तस्यां विभक्तौ तस्मिन् वचने अस्ति इति। तर्हि तुल्यार्थैः इति तृतीया विभक्तिः बहुवचनं, यथा बालकैः। अतुलोपमाभ्याम् अत्रापि तृतीया विभक्तिः द्विवचनं भवति। तृतीया इति प्रथमा विभक्तिः एकवचनम्, अन्यतरस्याम् इति अव्ययं पदम्। अत्र विग्रहः कुत्र अस्ति? यतोहि पदच्छेदः पदार्थोक्तिः, तदनु अस्ति विग्रहः। तर्हि अत्र विग्रहः कुत्र वर्तते? अतुलोपमाभ्याम् इत्यत्र विग्रहः अस्ति। तर्हि कथं विग्रहः वदति? तूला च उपमा च तुलोपमे। न तुलोपमे अतुलोपमे, ताभ्याम् अतुलोपमाभ्याम्। तर्हि तुला पुनः उपमा इति शब्दद्वयाभ्यां विना अतुलोपमाभ्याम् इति कथनेन तुला पुनः उपमा इति अनयोः पदयोः वर्जनं भवति। तर्हि तुल्यार्थैः योगे काभ्यां विना अतुलोपमाभ्यां विना, नाम तुला पुनः उपमा इति शब्दद्वयं त्यक्त्वा तुल्यार्थैः योगे तृतीया विभक्तिः अन्यतरस्यां भवति, नाम विकल्पेन भवति। कैः योगे तृतीया भवति विकल्पेन? तुल्यार्थैः योगे। तुल्यः अर्थः येषां ते तुल्यार्थाः भवन्ति, तैः तुल्यार्थैः योगे। यस्य शब्दस्य अर्थः तुल्यः इति भवति, सः तुल्यार्थः। तर्हि अत्र तुल्यार्थैः इत्यस्ति बहुवचनं। तुल्यः अर्थः येषां शब्दानां, ते शब्दाः तुल्यार्थाः, तैः तुल्यार्थैः शब्दैः योगे तृतीया विभक्तिः विकल्पेन भवति। अन्यतरस्याम् इति कथनेन विकल्पेन। तर्हि एकवारं तृतीया भवति, पक्षे तु षष्ठी भवति। उदाहरणमस्ति पुस्तके, पश्यतु। तर्हि ज्ञातव्यम्, अत्र तुल्यार्थकः शब्दः भवेत्, तैः तुल्यार्थैः शब्दैः योगे तृतीया विभक्तिः विकल्पेन भवति, एकवारं षष्ठी भवति। यथा सदृशः इति पदमस्ति। सदृशः, पुनः तुल्यः, पुनः समः। पश्यतु, सदृशः, तुल्यः, समः, समानः, एतत् सर्वमपि तुल्यार्थकं पदम्। तर्हि एतैः तुल्यार्थैः योगे का विभक्तिः भविष्यति? तृतीया पुनः षष्ठी। तर्हि कृष्णस्य सदृशः, कृष्णेन सदृशः।
रामः कृष्णेन कृष्णस्य तुल्यः रामः कृष्णेन कृष्णस्य समः रामः इति मात्रा समः मातुः समः जन्मभूमिः मातुः समः षष्ठी भवति मात्रा समः सः मित्रेण समः सः मित्रस्य समः परन्तु सूत्रे अतुलोपमाभ्याम् इति पदं किमर्थमुक्तम् वदति तुला पुनः उपमा इति शब्दयोः योगे तृतीया विभक्तिः न भवति तर्हि यदि तृतीया न भवति केवलं षष्ठी यथा कृष्णस्य उपमा अथवा कृष्णस्य तुला तर्हि अत्र एतयोः पदयोः योगे तुलापदं पुनः उपमा इति पदम् एताभ्यां योगे षष्ठी एव भवति परन्तु एते द्वे पदे त्यक्त्वा तुलोपमाभ्यां विना अतुलोपमाभ्याम् इति उक्तम् तुला पुनः उपमा इति पदद्वयं त्यक्त्वा अन्ये ये तुल्यार्थाः सन्ति शब्दाः तैः तुल्यार्थैः शब्दैः योगे तृतीया विभक्तिः विकल्पेन भवति एकवारं षष्ठी एकवारं तृतीया तर्हि संस्कृतम् अमृतसमम् इति वदामः अमृतेन समः अमृतस्य समः अमृतस्य सदृशं संस्कृतम् अमृतेन सदृशं संस्कृतम् अमृतेन अपि भवति अमृतम् अपि भवति अमृतेन अमृतस्य उभयमपि भवति अमृतेन समं संस्कृतम् अमृतस्य समं संस्कृतम् परन्तु यदि उपमा भवति तर्हि संस्कृतस्य उपमा नास्ति केवलं संस्कृतस्य इति भवति न तु तृतीया तर्हि तुला उपमा इति शब्दौ त्यक्त्वा अन्ये ये तुल्यार्थाः शब्दाः सन्ति तैः तुल्यार्थैः शब्दैः योगे तृतीया भवति षष्ठी अपि भवति पक्षे इति विषयः ज्ञातव्यः तदनन्तरं सूत्रमस्ति चतुर्थी चाशिष्यायुष्य मद्रपत्र कुशलसुखार्थहितैः प्रथमं कार्यं पदच्छेदः चतुर्थी इति एकं पदम् च इति अपरं पदम् आशिष्य आशिषि इति अपरं पदम् आयुष्य मद्रपत्र मद्रपत्रहितैः इति अपरं पदम् चतुर्थी इति एकं पदं पुनः च इति अपरं पदम् आशिषि इति तृतीयं पदम् आयुष्य मद्रभद्र कुशल सुखार्थहितैः इति चतुष्पदात्मकं सूत्रम् इदम् चतुर्थी इति प्रथमा विभक्तिः एकवचनं च इति अव्ययं पदम् आशिषि इति सप्तमी विभक्ति एकवचनम् आयुष्य मद्रभद्र कुशल सुखार्थहितैः इति तृतीया विभक्तिः बहुवचनं वर्तते वदति आयुष्य मद्रभद्र कुशल सुखार्थहितैः योगे आशिषि गम्यमाने आशीर्वाद गम्यमाने चतुर्थी भवति चकारेण अन्यतरस्याम् इत्यस्य ग्रहणं विकल्पेन चतुर्थी तर्हि अनेन सूत्रेण चतुर्थी विभक्तिः भवति कैः योगे चतुर्थी भवति एतैः योगे आयुष्य च मद्र च भद्र च कुशलं च सुखं च अर्थश्च हितश्च आयुष्य मद्र भद्र कुशल सुखार्थहिताः तैः आयुष्य मद्र भद्र कुशल सुखार्थहितैः योगे एतैः पदैः योगे
आयुष्य मद्र भद्र कुशल सुखम सुखार्थः इति। पुनः हित शब्दयोगे एतेषां पदानां योगे यदा आशीर्वादः गम्यते आशीषि इति उच्यते। आशीर्वादः अस्ति चेत् तदा एव चतुर्थी विभक्तिः विकल्पेन भवति। यदा चतुर्थी न भवति तदानीं पक्षे षष्ठी विभक्तिः विधीयते। तर्हि पश्यामः उदाहरणं। वदति कृष्णस्य कृष्णाय वा आयुष्यं भूयात्। पश्यतु भूयात् इति क्रियापदम् आशीर्लिङ्ग लकारे भूयात् शुभं भूयात् इति उच्यते। तर्हि भूयात् अस्ति चेत् आशीर्वादः अस्ति न वा? आशीषि आशीर्वादः वर्तते। आयुष्य शब्दः अस्ति। यदि आशीर्वाद अर्थे आयुष्य शब्दः प्रयुज्यते तदा चतुर्थी भवति विकल्पेन। यदा चतुर्थी न भवति तदानीं षष्ठी। तर्हि कृष्णस्य कृष्णाय वा आयुष्यं भूयात्। कृष्णस्य कृष्णाय वा मद्रं भूयात्। अत्र वा कथनेन भवान् कृष्णस्य कुशलं भूयात् अथवा कृष्णाय कुशलं भूयात् इति वाक्यद्वयमपि शुद्धं भवति। तर्हि पश्यतु कृष्णस्य कृष्णाय वा भद्रं भूयात् कुशलं भूयात् सुखं भूयात् हितं भूयात् इति वक्तुं शक्नुमः। अत्र आयुष्यादीनां पर्यायवाचशब्दानाम् अपि ग्रहणं कर्तुं शक्यते। यथा चिरञ्जीवितम् आयुष्यं नाम दीर्घायु चिरञ्जीवी। तर्हि कृष्णस्य चिरञ्जीवितं भूयात् कृष्णाय चिरञ्जीवितं भूयात्। तर्हि चिरञ्जीवितम् इति पदं पर्यायपदम् अस्ति आयुष्य इत्यस्य। तथैव कुशलम् इत्यस्य निरामयम् कुशल इत्यस्य पर्यायवाचकम्। तर्हि निरामयं कृष्णस्य निरामयं भूयात् अथवा कृष्णाय निरामयं भूयात्। सूत्रं बहु सरलमस्ति। वदति आशीषि गम्यमाने आशीर्वादः यदि अस्ति पश्यतु क्रियापदं भूयात्। परन्तु यदि आशीषि न भवति आशीर्वादः नास्ति इति चिन्तयतु तर्हि अस्ति इति क्रियापदम्। अस्ति आशीर्लिङ्ग लकारः वा न? तर्हि अत्र आशीर्वादः न भवति। किमस्ति? आयुष्यम् अस्ति। कस्य? कृष्णस्य। तर्हि अत्र आशीर्वादः नास्ति परन्तु आयुष्यपदम् अस्ति। अतः अत्र चतुर्थी न भवति विकल्पे। चतुर्थी कदा भवति? यदि आशीर्वाद गम्यमाने भूयात् यथा आशीर्वाद अर्थे आयुष्य मद्र भद्र कुशल सुख अर्थ हित इत्यादि पदानि व्यवह्रियन्ते तदानीं चतुर्थी भवति विकल्पेन। एकवारं चतुर्थी एकवारं षष्ठी। यदि आशीर्वादः न गम्यते तर्हि केवलं षष्ठी भवति न तु चतुर्थी। कृष्णस्य आयुष्यम् अस्ति कृष्णस्य सुखम् अस्ति। परन्तु यदि भूयात् योजयामः कृष्णस्य सुखं भूयात् कृष्णाय सुखं भूयात् इति भवति। तर्हि अत्र अन्ये शब्दाः यथा प्रयोजनं सं हितं पथ्यम् इत्यादीनामपि पर्यायवाचित्वेन ग्रहणं भवति। तदनन्तरं व्याख्यानात् सर्वत्र अर्थग्रहणं भवति। अर्थग्रहणमपि कर्तुं शक्यते। मद्रभद्रयोः पर्यायत्वात् अन्यतरः न पठनीयः। सर्वेषाम् अर्थग्रहणं भवति परन्तु मद्रभद्र इति अनयोः पर्यायत्वात् मद्र इत्यस्य यः अर्थः भद्र इत्यस्यापि समानः अर्थः परन्तु मद्र भद्र उभयोः पठनं
सूत्रकारेण कृतम् अतः अस्माभिः अन्यतरः नाम एकस्य पृथक् पठनं न करणीयम् इति ग्रन्थकारेण उच्यते। अथवा पुनः मद्र अर्थे भद्रस्य प्रयोगः भद्र अर्थे मद्रस्य प्रयोगः न कर्तव्यः मद्र भद्र उभयोः ग्रहणं यतोहि कृतम् अस्ति। तर्हि अनेन सूत्रेण चतुर्थी विकल्पेन विधीयते यदा चतुर्थी न भवति तदानीं षष्ठी भवति कदा आशीर्वादार्थे आसीसी इति चकारेण विकल्पेन विधानं चतुर्थी यदा चतुर्थी न भवति तदा षष्ठी। एतेषां शब्दानां पुनः तेषां पर्यायवाचि शब्दानाम् अपि ग्रहणं भवति। प्रथमसूत्रे तुल्यार्थकैः शब्दैः योगे तृतीया विभक्तिः विकल्पेन भवति यदा तृतीया न भवति तदा षष्ठी भवति। परन्तु तुला उपमा इति शब्दद्वयं त्यक्त्वा अन्ये ये तुल्यार्थाः शब्दाः सन्ति तेषाम् एव शब्दानां योगे विकल्पेन तृतीया भवति पक्षे तु षष्ठी भवति। तर्हि अहं चिन्तयामि सूत्रद्वयं भवतां सर्वेषां कृते स्पष्टं स्यात्। भवन्तः यदि प्रश्नं प्रष्टुम् इच्छन्ति कमेण्ट् बाक्स् मध्ये भवन्तः लेखितुम् अर्हन्ति। भवन्तः यदि चिन्तयन्ति एतत् अन्येषां कृते अपि उपकाराय स्यात् लाभाय स्यात् तर्हि अन्येषां कृते प्रेषयन्तु। अस्तु मित्राणि, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। नमो नमः।